श्री गुरुभ्यो नमः वंदे वेदांत देशिकं श्री हयग्रीवस्तुतौ विंशतितमः श्लोकः पूर्वश्लोके तव पादपद्मे मम प्रणामाः समेधिशिरन् वर्धन्ताम् इति अभिलष्य प्रकृतश्लोके तव पादपंकजे विद्यमानाः पादरेणवः परागाः मयि कीदृशान् प्रभावान् जनयेयुः इति विवृणोति कविः। ब्रह्मलिपिः शिरोलिपिः ललाटलिखितम् इति लोकव्यवहारेषु अत्यन्तसुप्रसिद्धं पदमिदम्। सृष्टिकर्ता चतुर्मुखब्रह्म जीवस्य उत्पत्तिकाले एव अयं सम्पन्नो भूत्वा सकलसौख्यानि अनुभवतु इति वा, अयं दरिद्रस्सन् कष्टं प्राप्नुयात् जीवने इति वा ललाटे लिखति इति। तदाधारेणैव जीवस्य यात्रा प्रचलति इति च अत्र ऐतिह्यम्। जीवस्य कर्म फलानुसारेण ब्रह्मणः लिपिः इति अत्र व्यवस्था। अस्याः लिपेः परिवर्तनं सर्वथा न शक्यते इति, किन्तु अत्र कविः कलयति यत् ब्रह्मणा ललाटलिखितमपि परिमार्ष्टुं सम्मार्जयितुं वा क्षमा भगवतः पादधूलिः इति। तत्कथमिति जानीमो वयम् आदौ श्लोकानुसन्धानम्। विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयान् प्रसादो मयि नाथ भूयात्। अन्वयक्रमे पदविभागस्तावत् नाथ विलुप्तमूर्धन्यलिपिक्रमाणां सुरेंद्र चूड़ापद लालितानां त्वत् अंघ्रि राजीव रजकणानां भूयान् प्रसादः मयि भूयात्। प्रतिपदार्थः नाथ हे स्वामिन् विलुप्तः विशेषतः लुप्तः अदर्शनं लोपः यस्य वस्तुनः अभावः अथवा विद्यमानं वस्तु न दृश्यते तदा तस्य लोपः इत्युच्यते। मूर्धन्यलिपिक्रमः ललाटलिखितवान् लिखितवाक्यानि लिपिक्रमः अर्थात् लिखितं वाक्यं वाक्यानि वा, अयं सुखी भवतु अयं दुःखी भवतु इति ब्रह्मणा मनुष्यस्य मूर्ध्नि अर्थात् ललाटे यल्लिखितं तत् लिपिः अक्षरसमूहः, लिपिक्रमः इति वाक्यसमूहः एव विवक्षितः। तादृशलिपिक्रमाणां ब्रह्मणः वाक्यानां सुरेन्द्रचूडापदलालितानां सुरेन्द्रैः, सुरः देवः सुरेन्द्रः इन्द्रः, सुरेन्द्रैः अर्थात् इन्द्र ब्रह्म इत्यादि देवताभिः, चूडापदैः मौलिभिः लालितानां श्लाघितानां त्वत्पादारविन्दप्रणतिकाले शिरोभूषणत्वेन ऊह्यमाणा इति भावः। त्वदङ्घ्रि राजीव रजकणानां त्वत् तव अङ्घ्रि पद राजीव पङ्कज रजकणानां परागलेशानां भूयान् महान् प्रसादः अनुग्रहः भूयात् भवतु। तात्पर्यं तावत् हे नाथ तव पादपङ्कजयोः धूलेः लवलेशस्य अनुग्रहः मम भवतु इति आशास्यते। अत्र कीदृशीयं भगवतः पादारविन्दरजक्कणानां महिमा इत्यत्र उच्यते। स रजः मम ललाटलिखितमेव परिमार्जयितुं परिमार्ष्टुं क्षमः ब्रह्मादिदेवगणस्यापि शिरोधार्यः तव पादकणः पादस्य रजक्कणानाम् अनुग्रहः प्रसादः मम भवतु इति प्रार्थयति कविः। अग्रिमः श्लोकः अग्रिमे भागे चर्च्यते। निगमान्तमहादेशिकाय नमः। विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयान् प्रसादो मयि नाथ भूयात्।